वदिष्यामि सत्यं वदिष्यामि तन्मावतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारो ॐ शान्ति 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 दीर्घं यास्यामः वर्णस्वरः माप्रावरं कामसंधानः इत्युक्तस्यैकाध्यायः सकलौ यशः सकलौ ब्रह्मवर्चसः अनादसगुम्भिलाया उपनिषदं यास्यामः वर्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिमित्यमधिप्रजमध्यात्मा नारायणगुम्भिलायित्या सृष्यते अदादिलोका विधिमोर्वरूपम् व्यावृत्तररूपम् वायुसन्धानम् नित्ययोगम् अदादियोगम् आज्ञोर्वरूपम् आदित्य उत्तररूपम् आमन्दन्तिः वैद्युतसंधानम् नित्यनित्यौलिकम् अदादिविद्यम् आचार्यपूर्वरूपम् अन्तेवादियुत्तररूपम् विद्यासन्धिः प्रवचनयोगसंधानम् नित्यनिविद्यम् अदाद्विप्रजम् मातापूर्वरूपम् विनोत्तररूपम् प्रजासन्धिः प्रजनयोगसंधानम् नित्यनिप्रजम् अदाध्यात्मम् अहराहनपूर्वरूपम् उत्तरानरुत्तररूपम् वाग्सन्धिः जिह्वासन्धानम् नित्यध्यात्मा इति मावगादकुण्ठिताः जयेव वेदावगादकुण्ठिताभ्याज्ञानाभेद
चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः ततो भवति आकाशशैलब्रह्म अध्यात्मं प्राणारामं मनः शान्तिसमृद्धममृता प्राचीन योग्यो चन्द्रमानक्षत्राणि वनस्पतय आकाशात्मा
मारुततुल्यवेगं जितेन्द्रियं भक्तिमतां वरिष्ठं वातात्मजं वानरदूतमुख्यं श्रीरामदूतं शिरसा नमामि भक्तिरबलं यतो दैत्यं निर्भजत्वम् अलोकदा अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात्तवेत् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीतमग्नगन्तारं वन्दे लङ्काभजङ्करम् आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् रामभक्ताञ्जनेयस्व